नित्यागतानन्तनित्या नन्दिनी जनरञ्जिनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रि कालरात्रिस्त्रिलोचनी भद्रकाली कराली च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मीर्मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिराधरावेला लोकमाता हरिप्रिया पार्वती परमादेवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली मा पञ्चिका वाग्मी हविप्रत्यधिदेवता देवमाता सुरेशानां देवगर्भाम्बिका धृतिः सङ्ख्या जातिक्रिया शक्ति प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थी भेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी जया च विजया चैव जयन्ती च पराजिता कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्ति श्रीशक्तिर्ब्रह्मविष्णु शिवात्मिका इडा पिङ्गलिका मध्या मृणाली तन्तुरूपिणी यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रभादेवी षडङ्गादिपदक्रमा शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी एकाक्षरपरा तारा भवबन्धविनाशिनी विश्वम्भराधराधारा निराधाराधिकस्वरा राकाकुहूरमावास्या पूर्णिमानुमतिद्युति सिनीवाली शिवावश्या वैश्वदेवी पिशङ्गिला पिप्पला च विशालाक्षी रक्षोघ्निवृष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी शारदा शरसन्धाना सर्वशस्त्रस्वरूपिणी युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी गङ्गा सरस्वती वेणी यमुना नर्मदापगा समुद्रवसना वासा ब्रह्माण्डश्रेणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी कालिका चक्रिका देवी सत्या तु पटुका स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भराधरा कर्त्री गणार्गणविभञ्जिनी सन्ध्या रात्रिर्दिवा ज्योत्स्ना कलाकाष्ठा निमेषिका उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला कीलिका शोका मल्लिका नवमल्लिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका कौशिकी वैदिकी देवी सौरीरूपाधिकातिभा द्विग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा श्रीसौम्यलक्षणातीता दुर्गासूत्रप्रबोधिका श्रद्धा मेधा कृतिप्रज्ञा धारणा कान्तिरेव च श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मनीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रयनिर्मुक्ता गुणत्रय विवर्जिता ईषणत्रयनिर्मुक्ता सर्वरोगविवर्जिता योगिध्यानान्तगम्या च योगध्यानपरायणा त्रयीशिखा विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मवती कृती गौतमी गोमती गौरी ईशाना हंसवाहिनी नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा स्तम्भिनी क्षोभिणी मारी भ्रामिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादुर्गा। रणदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीता बिन्दुनादकलात्मिका दशवायुजयाकारा कला षोडशसंयुता काश्यपी कमलादेवी नादचक्रनिवासिनी मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी श्रीकाया श्रीकला शुभ्रा कर्मनिर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीवनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी काशिका क्षमा सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी शक्या शाम्बरी चक्रधारिणी दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः चिन्तामणिश्चिदानन्दा पञ्चबाणप्रबोधिनी बाणश्रेणी सहस्राक्षी सहस्रभुजपादुका सन्ध्यावली स्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा वासवी वारुणी सेना कुलिका मन्त्ररञ्जनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्त्रब्राह्मणविद्यार्था नादरूपा हविष्मती अथर्वणी श्रुतिशून्या कल्पनावर्जिता सती सत्ता जाति प्रमामेया प्रमिति प्राणदागतिः अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वभर्त्रीक्षराक्षरा हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी कोकिला कुलचक्रेशा पक्षति पङ्क्तिपावनी सर्वसिद्धान्तमार्गस्था षड्वर्णावरवर्जिता शररुद्रहराहन्त्री सर्वसंहारकारिणी पुरुषा पौरुषी तुष्टी सर्वतन्त्रप्रसूतिका अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी भार्गवी याजुषी विद्या सर्वोपनिषदास्थिता व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा जगज्जराजनित्री च पञ्चकर्मप्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। 18 चतुष्षष्टि पीठिका विद्यया युता कालिकाकर्षणश्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मी जरामरणनाशिनी श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देवमाता च अष्टपुत्राष्टयोगिनी अष्टप्रकृतिरष्टाष्ट विभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्भरी महाशोणा गरुडोपरि संस्थिता सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्ता सर्वविद्याधिदेवता मन्त्रव्याख्याननिपुणा ज्योतिशास्त्रैकलोचना। इडा पिङ्गलिका मध्या सुषुम्ना ग्रन्थिभेदिनी कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका वैनायकी वरारोहा श्रोणी वेला बहिर्बलिः। जम्भिनी जृम्भिनी जम्भकारिणी गणकारिका शरणी चक्रिकानन्ता सर्वव्याधिचिकित्सकी। देवकी देवसङ्काशा वारिधि करुणाकरा शर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थपरा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा। सबन्ध्वानन्दसन्दोहा व्योमाकारा निरूपिता गद्यपद्यात्मिका वाणी सर्वालङ्कारसंयुता। साधुबन्धपदन्यासा सर्वौका घटिकावलिः षट्कर्मी कर्कशाकारा सर्वा कर्मविवर्जिता। आदित्यवर्णा चापर्णा।